श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः गोपाललक्ष्मी नमस्तेऽस्तु गोवर्धनधर प्रिये क्षीरं देहि दधिं देहि आद्यं देहि मे गोपेश्वरी ॐ ह्रीं श्रीं ह्रीं गोपाललक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः गोपाललक्ष्मी नमस्तेऽस्तु गोवर्धनधर प्रिये क्षीरं देहि दधिं देहि आद्यं देहि मे गोपेश्वरी ॐ ह्रीं श्रीं ह्रीं गोपाललक्ष्म्यै नमः